अष्टमी चन्द्रविद्धा च तनिकस्थलशोभिता पुष्पाभना सा दण्डविराजिता ताराकान्तितिरस्कारिणा सा भरणभामेशमानसा अनाकलितसादृश्यचुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता तन्मध्यपट्टबन्धवलिच्छन्ना अरुणारुणकौसुम्भवस्त्रभास्पत्तकीटवी सर्वारुणा वैभव भण्डासुरवधोक्षिप्तशत्रुसेनासमन्विता सम्पत्करीक्षमाग्निसन्दग्धकामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटपर्यन्तमध्यकूटस्वरूपिणी कुलसङ्केतपालिनी रुदिता विष्णुग्रन्थिविभेदिनी यागक्रमाराध्या रहस्तर्पणतर्पिता हिमा नित्ययौवनामदशालिनी मदघूर्भूः चन्दनद्रवदिग्धाङ्गी चाम्बेयाकारा कुरुकुल्लाकुलेश्वरी सेविता कुमारगणनारूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी सुभ्रूशोभतिमती क्षोभिणी।